श्रीराम श्री सह सीतया हुत वैवाहिके साक्षिणी दत्वा चाहुति पंचकरम पंचकम निज कर सौवर्ण भूषाचित लाजैर्होम समर्पण परिणय स्थाने समारोपण सीता राघवयोर्विवाह समये कुर्यात्सदा मङ्गलम् लक्ष्मे सावधाना सुमहोर्ते सावधाना श्रीलक्ष्मी नारायणध्याना सावधाना कौसल्यासुतपोषणम् वरधनुर्वेदाङ्गसम्पादनम् सद्विद्याचरणम् बलाति मैत्री रघुस्वामिनः मारीचादिसुबाहु सैन्य दलनम् यज्ञे मुने पालनम् सीताराघवयोर्विवाहसमये कुर्यात् सदा मङ्गलम् सुलक्ने परिपालनाय विपिनम् श्रीरामचन्द्राकृतिः गत्वा लक्ष्मण जानकी परिवृतो हत्वा च लङ्काधिपम् प्राप्यायोध्य मदोक् पुरीम् पावनयुतः पट्टाभिषिक्तः परम् सीताराघवयोर्विवाहसमये कुर्यात्सदा मङ्गलम् सुलक्ष्मे सावकाना सुमहोर्ते सावका श्रीलक्ष्मे नारायणध्याना सावधानत्नाञ्चितमेखलाम् कटितटे हारांश्च कण्ठे वहन्ने दिव्यत्न किरीटशोभिषिकरैः देवादिभिर्वन्दितः सीतेश सुर वनकरो रामावतारो हरिः सीता राघवयोर्विवाह समये कुर्यात्सदा मङ्गलम् सुलग्ने सावधाना सावधान लक्ष्मी नारायण ध्याना सावधाना ईरङ्गे गरुडाचले करिगिरो वल्विल् तथा किं शुके मधुरांत के श्रीचित्रकूटे मधुरान्त तथा तिष्ठन् भक्तजनाय दर्शनमसो यो यच्छति प्रार्थितः श्रीरङ्गादि समस्त धाम कुर्वन्तु वाम् मङ्गलम् लक्ष्णे सावधाना शुभमोर्धे सावधाना श्री शिष्टम् परमेश्वरम् च परमम् आगस्त्यकम् पौष्करम् श्रीप्रश्नम् च कपिञ्जलम् च कपिलम् पात्मम् तथा सात्वतम् पाराशर्यमिति प्रसिद्धनिगमे सम्पूज्यमानो हरिः श्रीरङ्गादि समस्त धाम निलयः कुर्वन्तु वाम् मङ्गलम् सावधाना सुभो सावधाना श्रीलक्ष्मी नारायण सा ोपनिदश्च दा, गणाश्च विविध वेदाश्चोपनिषद्गणाश्च विविधाः साङ्गाः पुराणान्विताः वेदान्तागममन्त्र तन्त्र स्मृतयः तर्का स्मृतीनाम् गणाः गाधालङ्कृतिकाव्यटकयुताः शब्दा जनानायुताः श्रीमद्राघव गुणानुकीर्तनपराः कुर्वन्तु वाम् मङ्गलम् सुलक्ष्मे सावधाना शुभमुर्ते सावधाना श्रीलक्ष्मी చతుర్దశ భువనా అనేక కోటి బ బ్రహ్మాండా ఇంద్రానియమ నిరుతి వరుణ ఈశానాద్యష్ట దిక్పాలకానా అనవరత విధి విధాయమాన అనవరత విధాయమాన దగ దగాయమాన జాజ్వల్యమాన అలంకారాణ ఋగ్యజుస్ సామాధర్వ

नालायरप्रबन्धादि द्राविडगाधाना अस्त्य देवदेवस्य भगवतो नारायणस्य श्रियः पतेः पुरुषोत्तमस्य श्रीसीतासमेतस्य श्री कोदण्डरामस्वामिनः दिव्यकल्याणमहोत्सवमुहूर्तकाले सुतिथिम् सुवारम् सुनक्षत्रम् सुयोगम् सुकरणम् सुचन्द्रताराबलम् अनुकूलम् शुभा शोभनाः सर्वे ग्रहाः सम्यक् शुभैकादश बलदा वरदास्तु प्रीतास्तु प्रसन्ना वरदा भवन्तु लक्ष्मे सावधाना शुभमुहूर्ते सावधाना श्रीलक्ष्मी नारायण ध्यान सावधा

थ श्रा दा सन्दय न इंद्रेण मदे ध्रवन द्रवेण हमीषा तस्म देवा अति ब्रम अयंत ब्रह्म नपति अत्य शुभ सय చెప్పేటువంటిది సీతారాములు రూరు కూడా పరస్పరం ఒకరి శరస్సుపై ఒకరు ఒకరి బ్రహ్మరంధ్రంపై బెల్లాన్ని ఉంచుకుని గొప్పగా వివాహ సమయంలో సమస్త శాంతులను పొందుతూ ఉన్నారు అగ్ని సాక్షిగా ఏకమవుతూ ఉండేటువంటి సమయం ఇందిరమోవిందోవిందష్మీ రమణ గోవిందోవింద